इन्दुकोटितेजकीर्ण सिन्धुभक्तवत्सलम्। नन्दनात्रिसूनुदत्त इन्दिराक्ष श्रीगुरुं गन्धमाल्य अक्षतादि वृन्ददेव वन्दितं। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। मायापाश अन्धकार छायादूत भास्करम् आयताक्षि पाहि श्रिया वल्लभेश नायकम्। सेव्य भक्त वृन्दवरद भूयो भूयो नमाम्यहम्। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। चितजादिवर्गषटकमत्तवारणाङ्कुशं तत्त्वसारशोभितात्म दत्तश्रियवल्लभम्। उत्तमावतारभूत कर्तृभक्तवत्सलम्। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। व्योम आप वायु तेज भूमिकर्तृमीश्वरं कामक्रोध मोहरहित सोमसूर्यलोचनं। कामितार्थदातृभक्त कामधेनु श्रीगुरुं। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। पुण्डरीक अयताक्ष कुण्डलेदुतेजसं चण्डदुरितखण्डनार्थ दण्डधारि श्रीगुरुं। मण्डलीक मौलिमार्तण्डभासिताननं। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। वेदशास्त्रस्तुत्यपाद आदिमूर्ति श्रीगुरुं। नादकलातीतकल्प पादपादे सेव्ययं। सेव्य भक्त वृन्दवरद भूयो भूयो नमाम्यहम्। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। अष्टयोगतत्त्वनिष्ठ तुष्टज्ञानवारिधिं कृष्णावेणीतीरवार पञ्चनद्यसङ्गमं। कष्टदैन्य दूरभक्त तुष्टकामदायकं। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। नारसिंह सरस्वतीश नाममष्टमौक्तितं। हारकृत्य शारदेन गङ्गाधराख्यात्मजं। धारणीकदेवदीक्ष गुरुमूर्तितोषितं। परमात्मानन्दश्रिया पुत्रपौत्रदायकं। वन्दयामि नारसिंह सरस्वतीश पाहि माम्। नारसिंह सरस्वती अष्टकं च यः पठेत् घोरसंसारसिन्धु तारणाख्यसाधनं। सारज्ञानदीर्घ आयुरारोग्यादि सम्पदा चारुवर्ग काम्यलाभ वारं वार यज्जपेन। वन्दयामि नारसिंह सरस्वतीश पाहि माम्।